चतुस्त्रिंशत् दशकं 34 गौतमशापम्। स्वर्वासिभिर्गौतमकीर्तिरुच्चैः गीतासभासु त्रिदशैः सदेति आकर्ण्य देवर्षिमुखात् कृतघ्ना द्विजा बभूवुः किल शीर्षचित्ताः। तैर्मायया सन्नमृतिः कृता गौः सा प्रेषिता गौतमहोमशालाम् आगान्मुने जुह्वत एव वह्नौ ओङ्कारमात्रेण पपात चोर्याम्। हता हता गौरिह गौतमेनेति उच्चैर्द्विजाः प्रेचय मुनिं निनिन्दुः सचेदकोपः प्रलयानलाभः तान् रक्तनेत्रः प्रशपन्नुवाच। व्रतेषु यज्ञेषु निवृत्तिशास्त्रेषु अपि द्विजावो विमुखत्वमस्तु निषिद्धकर्माचरणे रतास्त स्त्रियः प्रजार्गोऽपि तथा भवन्तु। सत्सङ्गमो मास्तु जगज्जनन्याः कथामृते वो नरतिः खलु स्यात् पाषण्डकापालिकवृत्तिपापैः पीडा भवेद्वो नरकेषु नित्यम्। उक्त्वैव मार्यो मुनिरेत्य गायत्री आख्यां कृपार्द्रां भवतीं ननाम त्वमाथ दुग्धं भुजगाय दत्तं दातुः सदा नर्थदमेव विद्धि। सदीदृशी कर्मगतिर्महर्षे शान्तिं भजस्वं तप एव रक्ष मा कुप्यतामेव मृषे निशम्य महानुतापार्द्रमना बभूव। शप्ताद्विजा विस्मृतवेदमन्त्रा लब्ध्वा विवेकं मिलिता मुनिं तं प्राप्ताः प्रसीदेति मुहुर्वदन्तो नत्वात्र पानम्रमुखा अतिष्ठन्। कृपार्द्रनेत्रो मुनिराहनः स्यात् मृषार्वचो मे नरके वसेत् जायेत विष्णुर्भुवि कृष्णनामा वन्देत तं शापविमोचनार्थम्। स्वपापमुक्त्यर्थमनन्तशक्तिं देवीं सदा ध्यायत भक्तिपूताः सर्वत्र भूयात् शुभमित्युदीर्य गायत्री दध्यौ भवती महर्षिः। मुञ्चानि मा वाक्षरमन्यचित्ते कृतज्ञता मास्तु ममान्तरङ्गे निन्दानि मा सज्जनमेष भीतो भवानि पापाद्वरदे नमस्ते। ॐ श्रीमात्रे नमः।